अस्य स्री, श्री श्रीशिवरक्षास्तोत्रमन्त्रस्य यज्ञवल्क्यऋषिः श्रीसदाशिवो देवता अनुष्टुप्छन्दः श्रीसदाशिवप्रीत्यर्जे शिवरक्षास्तोत्रजपे विनियोगः चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां नरः गङ्गाधरः शिरः पातु पालमर्थेन्दुशेखरः नयने मदनध्वंसि कर्णौ सर्पविभूषणः घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः भुजो भूभारसंहर्ता करोपातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं पातु कण्ठं व्याघ्राजिनाम्बरः स्कन्धिनी पातु दीनार्ता शरणागतवत्सलः पूरूमहेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फो पातु गणाधिपः चरणोकरुणा सिन्धुः सर्वाङ्गानि सदा शिवः एतां शिवबलोपयतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुध्यमाप्नुयात् गृहभूतपि स साध्यः त्रैलोक्यै विचरन्ति मे दूरादासु पलायन्ते शिवनामाभि अभयं करनामेदं कवचं पार्वतीपतेः भक्त्याभिवर्ति यः कण्ठे तस्य वचं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रतरुत्थाय योगीन्द्रो यज्ञवल्क्यः तथा लिखत् इति श्रीयज्ञवल्क्यप्रोक्तं शिवरक्षास्तोत्रम्